नमो नमः। अद्य अहं वेदवल्लीमडपल्लौ अद्भुतां पाकानुभूतिं लब्धवती। एकैव भुक्तुं गतवत्यहं। सात्विकभोजनं स्वादयन्ती हृष्ट्वा अभवम्। प्रथमं मां नन्नारिशर्बतं स्वागतार्थं प्रदत्तम्। अनन्तरं कोसम्बरी, नुचिनुण्डे, पद्मबीज आम्रपच्चडी, शिग्रुपत्रसूपम् इत्यादीनि आस्वादितानि। मुख्याहारे 7 प्रकाराः कलन्दसादं, पुलियोगरे, बिसिबेळेबात्, वाङ्गीबात्, ओरुळु चित्रन्नम्, उल्लियोदरे, कडुगोगरे च। अन्ते दध्योजनं मावडु उप्पिनकायेन सह। मिष्टान्नानि तिरट्टपाल् तथा गुल्कन्द् केसरी। अनन्तरं निर्गुडः काफ़ीरसयुक्तः कोद्रवहिमः विना मधुरा उपहाररूपेण दत्तः। मुरुक्कु नाम फलेचोदकं दत्तं। पश्चात् गुलाबदुग्धचायं तथा बीडः। अथ सर्वेभ्यः उपरि माम् अत्यन्ततुष्टां कृतवद यत् तत्र परम्परागतचित्राणि, कलात्मक आसनानि, काञ्चन भाण्डानि च यभोजनं देवतार्पणवत् अनुभूतितम्। उपरितले काञ्चीबनारसरजतपटाः, रजताभरणानि, पारम्पर्यपीतलप्रतिमाः च आसन्। तुलसीमण्डपं, पुरातनकूपः, कोलं च तस्य स्थलस्य दैवीं प्रीतिं सस्मार। अद्य अहं बाल्यगृहस्मृतिम् अनुभूय पूर्णहृदया निर्गता। एषा स्वानुभवक्षणिका मम मनसि शान्तिं नीतवती। अहम् अपि ब्रह्माण्डाय प्रार्थये यत् कदाचित् एवमेव शान्तिमयं परम्परासम्पन्नं गृहं मम भवेत्। नमो नमः।